श्रीऋणहरगणेशस्तोत्रम् अतिस्तोत्रम्। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेणे प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। अतिस्तोत्रम्। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। अतिस्तोत्रम्। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। अतिस्तोत्रम्। सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे।
अधिस्तोत्रम् सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेणे प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे अधिस्तोत्रम् सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे अधिस्तोत्रम् सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे अधिस्तोत्रम् सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे हिरण्यकशिपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे अधिस्तोत्रम्
सृष्टियादो ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्जितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे हिरण्यकशिपुवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे महिषस्य वधे देव्या गणेनाथं प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेणे प्रपूजितः सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणेनाशं करोतु मे श्रीऋणहरिस्तोत्रं सम्पूर्णम्।